हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्ष्यायाः 41तमं दिनं। वयं गतकक्ष्यायां कानिचन सूत्राणि दृष्टवन्तः। तोः षि शात् यरोनुनासिके अनुनासिको वा खरिच। तत्र तोः षि इत्येतत् ष्टुत्वनिषेध सूत्रं तथा शात् इत्येतत् श्चुत्वनिषेधसूत्रं। यरोनुनासिके अनुनासिको वा एतत्तु अनुनासिकविधायकं सूत्रम् अस्ति। तथा खरिच इत्येतद् चर्त्वविधायकं सूत्रम् अस्ति। तद्वयं दृष्टवन्तः। तत्र तोः षि तन्नाम यत्र यत्र तु वर्णात् परं षकारः भवति तदानीं तु तवर्गस्य ष्टुत्वं न भवति इति अत्र उच्यते। तत्र उदाहरणं तत्षष्ठः तथा संषष्ठः एवम् उदाहरणानि। अत्र तु वर्गः इत्येवं स्मर्तव्यम्। अनन्तरं तत्र षकारः नास्ति, अत्र ष्टुः इति नास्ति, तोः षि इत्येव अस्ति। अतः पञ्चवर्णाः तवर्गीयाः ये सन्ति तेषां परे यदा षकारः भवति तत्रैव निषेधः। अनन्तरं शात् इत्येतत्तु निषेधविधायकं सूत्रमस्ति। अत्र षकारात् परं तवर्गीयस्य श्चुत्वं न भवति। तत् इत्युक्ते यत्र षकारः ततः परं तवर्गीयवर्णः कश्चन भवति चेत् तदानीं तवर्गीयवर्णस्य श्चुत्वादेशः न भवति इत्येव अत्र उच्यते। अत्र उदाहरणं प्रश्नः विष्णः एवं उदाहरणद्वयमेव दृश्यते। तत्र षकारात् परं नकारः तवर्गीयः वर्तते, पुनः विष्णः इत्यत्रापि षकारात् परं तवर्गीयः नकारः तत्र वर्तते। एतद् स्पष्टमिति मन्ये। तथा अग्रिमं सूत्रं वयं दृष्टवन्तः। यरोनुनासिके अनुनासिको वा इत्यत्र यत्र यत्र यर्वर्णः अनुनासिकवर्णात् पूर्वं भवति तत्र यर्वर्णो नाम हकारं विहाय अन्यानि सर्वाणि व्यञ्जनानि तत्र सङ्गृहीतानि भवन्ति। तत्र यदा यर्वर्णः अनुनासिकवर्णात् पूर्वं भवति तत्र यर्वर्णस्य अनुनासिकादेशः भवति इति अत्र उक्तं। तत्र उदाहरणानि अपि वयं दृष्टवन्तः। एतत् मुरारि, तत्र एतन् मुरारि इति भवति। अत्र वा इति विकल्पार्थकपदमस्ति इति कारणेन एतत् कार्यं वैकल्पिकं भवति, अतः रूपद्वयं सम्भवति। अतः एतन् मुरारि तथा एतत् मुरारि एवं रूपद्वयमपि शक्यते। पुनः जगन्माता जगन्माथा, अनन्तरं वाङ्मयं षण्मुखः एवं तत्र अनुनासिकादेशः तत्र भवति इति ज्ञेयम्। ततः परं तत्र एकं वार्तिकमपि दृष्टवन्तः। प्रत्यये भाषायां नित्यं, तत्र वार्तिके यत्र यत्र प्रत्यये परे यर्वर्णः भवति तत्र भाषायां तन्नाम लोकप्रयोगेषु तत्र अनुनासिकसन्धिः अथवा अनुनासिकवर्णादेशः नित्यं भवति इति उक्तम्। अतः यत्र यत्र अप्रत्यय स्थाने अस्य सूत्रस्य प्रसक्तिः भवति तत्र वैकल्पिकं कार्यं भवति, परन्तु यत्र प्रत्यययोजनं भवति तत्र अवश्यं तत्र अनुनासिकादेशः करणीयः इति अर्थः। पुनः तत्र द्वौ एव प्रत्ययौ सर्वत्र भाषायां दृश्येते यत्र अस्य अनुनासिकादेशस्य प्रसङ्गः अस्ति। उदाहरणं मयट् तथा मात्रच् एवं प्रत्ययद्वयमेव तत्र दृश्यते। अतः अत्र उदाहरणानि पश्यामः चेत् तन्मात्र तथा वाङ्मय, पुनः त्वङ्मय, चिन्मय एवं अत्र सर्वत्रापि अनुनासिकादेशः विकल्पेन न भवति, सर्वत्र नित्यम् आदेशः भवति। अतः तत्र सर्वत्रापि एकमेव रूपं भवति। अतः तन्मात्र वाङ्मय त्वङ्मात्र त्वङ्मय चिन्मय इत्यत्र सर्वत्रापि
एकमेव रूपं भवति इत्यपि ज्ञेयम्। अनन्तरं तत्र मृण्मय, अम्मय, षण्णां, वच्मि तत्र सर्वत्रापि अस्माभिः दृष्टं। तेन तत्र एरोनुनासिको अनुनासिके एरोनुनासिके अनुनासिको वा इत्येतत् सूत्रं समाप्यते। तत् सूत्रं तत्र अनुनासिकप्रकरणे एतद् एकमेव सूत्रम् अस्ति। ततः परं चर्त्वसूत्राणि प्रकरणं वयम् आरब्धवन्तः। तत्र खरिच वावसाने एवं सूत्रद्वयं तत्र वर्तते। तत्र खरिच इत्यत्र यत्र झल् वर्णः खर् वर्णात् पूर्वं भवति तत्र झल् वर्णस्य चरादेशः भवति इति सूत्रार्थः। अत्र पदान्ते इति नास्ति। यत्र कुत्रापि मध्ये अपि कुत्रचित् खर् वर्णात् पूर्वं, खर् वर्णो नाम वर्गप्रथमाः वर्गद्वितीयाः शकारः षकारः सकारः, एतेषां पूर्वं यदा झल् वर्णः भवति, झल् वर्णो नाम वर्गपञ्चमान् विहाय अन्यानि व्यञ्जनानि, तथा शकारः षकारः सकारः हकारः, तत्र पुनः चरादेशः भवति। चरादेशे नाम वर्गप्रथमाः आदेशाः भवन्ति। परन्तु शकार षकार सकाराणां तत्र आदेशाः तत्तुल्याः ते एव वर्णाः तत्र भवन्ति। अतः तत्र भेदः न दृश्यते परप्रक्रियायां। परन्तु यत्र वर्गीयव्यञ्जनानि वर्गपञ्चमान् विहाय अन्यानि वर्गीयव्यञ्जनानि यत्र भवन्ति तत्र वर्गप्रथमाः भवन्ति इत्यपि ज्ञेयम्। अत्र पुनः झल् वर्णः यदि वर्गप्रथमः भवति तस्मिन् स्थाने पुनः चर्तुम् अवश्यं भवति। पुनः तत्रापि पुनः स एव वर्णः तत्रापि भवति। अतः तत्र अस्य सूत्रस्य कार्यात् पूर्वं परं च क्वचित् समानमेव रूपं दृश्यते यत्र झल् वर्णः वर्गप्रथमः भवति। अस्तु, तद् ज्ञेयम्। अनन्तरम् अत्र युक्ति, तत्र युक्ति इति रूपम्, अनन्तरं भेतृ, युत्सते, रामश्च, लप्स्यते, एवं रूपाणि वयं दृष्टवन्तः तत्र। अस्तु, इदानीं वयम् अग्रिमं सूत्रं प्रति गच्छामः। तत्र विरामो अवसानम् एतत् सूत्रं पठामः। वस्तुतः अग्रिमं सूत्रम् अस्माकं पाठ्यक्रमे वावसाने इति भवति। अत्र करिच्, अत्र सूत्रद्वयम् अस्ति, चर्तुविधायके सूत्रे द्वे स्तः। तत्र खरिच तथा वावसाने। तत्र खरिच अस्य अध्ययनं समाप्तं। तत्र वावसाने इति पश्यामः चेत् वा अवसाने इति अस्ति। तत्र अवसान इति शब्दः प्रयुक्तः वर्तते। अत्र अवसानशब्दस्तु संज्ञाशब्दः, संज्ञापदम् इति उच्यते। अतः तत्र पुनः संज्ञासूत्रम् एकमस्माभिः पठनीयम् अस्ति। अतः विरामो अवसानम् इत्येतत् अवसानसंज्ञाविधायकं सूत्रम्। अतः विरामावसानं पठित्वा वयं पुनः वावसाने तत् सूत्रं पठामः। अस्तु, अत्र विरामो अवसानम् इत्यत्र पदद्वयम्, अत्र सरलमेव सूत्रं विरामः अवसानं। यत्र विरामः अवसानं नाम यत्र विरामः भवति सा स्थितिः अथवा तदेव अवसानम् इति आख्यायते इति अर्थः। तत्र अतः एतत् संज्ञासूत्रं पदद्वयं विरामः भवति चेत् विरामः एव अवसानम् इति संज्ञया ज्ञायते इति अर्थः। अत्र विरामो नाम कः? अत्र विरामः नाम अत्र शब्दशास्त्रे उच्चारणशून्यत्वमेव विरामः। यत्र यस्य कस्यापि वर्णस्य उच्चारणं न भवति तत्र विरामः अस्ति। इत्युक्ते विरामो नाम उच्चारणस्य विरामः तत्र वर्तते, अथवा अस्माकं प्रयत्नस्य विरामः तत्र वर्तते। अत्र कस्यचित् वर्णस्य उच्चारणार्थम् अस्माभिः प्रयत्नः न क्रियते, तन्नाम प्रयत्नस्य विरामः अस्ति। तन्नाम उच्चारणं न भवति, अतः शब्दः न उत्पद्यते, शब्दः न वर्ण उच्चारणं न उत्पद्यते। यत्र तथा भवति तदेव विरामः इति, अत्र तादृशभावः एव विरामः इति उच्यते। पुनः अतः वर्णानाम् अभावः, यदि वयं वदामः उच्चारणसमये वर्ण उच्चारणस्य शून्यत्वम् इति वदामः, परन्तु यदा लिखामः
तत्र वर्णस्य अभावः, अत्र वर्णः अग्रे नास्ति, अतः तस्य उच्चारणं न भवति, अतः तत्र विरामः, तथा अर्थः भवति। अतः वर्णानाम् अभावः, अतः तद् अवसानम् इति संज्ञया ज्ञायते। एतत् किमर्थं मया तत् स्थापितं न जानामि, अतः एतत् त्यजन्तु। अतः विरामः एतदिदानीं स्पष्टमिति मन्ये। अत्र अवसानं नाम उच्चारणं किमपि नास्ति, अत्र रिक्तस्थानं भवति, तद् अवसानम् इति नाम्ना ज्ञायते। अत्र सैलेण्ट् आल्फाबेट्स् इति न अत्र अस्तु, सैलेण्ट् आल्फाबेट्स् एतत् अत्र नास्ति एव। अत्र विरामः नाम उच्चारणस्य शून्यत्वं न, तन्नाम अत्र आङ्ग्लभाषया सैलेण्ट् वर्णाम् अथवा silent alphabet, if you take, it is not a gap in the pronunciation. You continuously pronounce, but you skip certain letters. That's a silent alphabets in English. But in actual virama means you will actually literally give the some gap between that. So balakaha gachati. So there's a gap in the middle. Or if you take any English alphabet which is silent, but still we ignore that letter and we refill with some other pronunciation at that point, and we continue. We will not actually give a break in that silent alphabets. So it's not, virama is not silent alphabets in English. So we cannot compare that, and English is not a phonetic language. Alright. अत्र इतोपि एकं ज्ञातम्। इदानीं विरामो नाम कः? तन्नाम वर्णस्य वर्णोच्चारणस्य शून्यत्वम् इति उक्तम्। तर्हि वयं कदा वक्तुं शक्नुमः अत्र विरामः अस्ति नास्ति इति पृच्छामश्चेत्, यत्र अर्धमात्रायाः अधिकः कालः वर्णोच्चारणस्य वर्णानोच्चारणस्य यत्र अर्धमात्रायाः अधिकः कालः भवति, तत्र विरामः अस्ति इति ज्ञातव्यम्। यदि एकं ज्ञातम्, इदानीं यत्किमपि वयं पठामः, तत्र एकं पदं पठामः, अवसानम् इति पठामः चेत् अत्र वर्णयोः मध्ये सर्वदा न्यूनातिन्यूनम् अर्धमात्राकालः अवश्यं भवेत्। यदि अर्धमात्राकालस्य अपेक्षया अधिकः कालः तत्र मध्ये भवति चेत् वर्णयोः उच्चारणे, तत्र विरामः अस्ति इति अस्माभिः स्वीकरणीयम्। अतः अत्र आधुनिकशैल्या किम् उच्यते? स्पेस् इति उच्यते। बालकः स्पेस्, गृहं स्पेस्, गच्छति, तत्र स्पेस् इति यद् उच्यते, तत्र अर्धमात्रायाः अधिकः विरामः तत्र दृश्यते, अधिकः कालः तत्र अनुच्चारणस्य दृश्यते। तादृशः कालः एव विरामः, तादृशः भावः एव विरामः इति ज्ञातव्यम्। यदि अर्धमात्राकालः भवति तर्हि तत्र संहिता इति नाम्ना ज्ञायते। प्रायशः भवन्तः जानन्ति। संहिता नाम यत्र अर्धमात्रा एव कालः द्वयोः वर्णयोः भवति, तदानीं संहिता नाम्ना ज्ञायते। यत्र अर्धमात्रायाः अधिकः कालः भवति तत्र विरामः इति नाम्ना ज्ञायते। अतः यत्र संहिता भवति तर्हि तत्र सन्धिकार्यं भवति, यत्र विरामो नाम तत्र सन्धेः अवकाशः न भवति। अस्तु, धन्यवादः। वयं पुनः मिलिष्यामः।